सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं द्वितीयस्कन्धः दशमोऽध्यायः। अथ श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणं भूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानां इह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषस्मृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिनां सतां ईशकथः प्रोक्ताः नानाख्यानोपबृंहिताः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते यो आध्यात्मिकोऽयं पुरुषः सोऽसौ एवादिदैविकः यस्तत्र उभयविच्छेदः पुरुषो यादिभौतिकः एकम् एकतराभावे यथा नोपलपामहे हृदयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो आयनम् अन्विच्छन् अपोस्राक्षी शुचिः तास्ववात्सी स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यथा बः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रिधा अधिदैवम् अथाध्यात्मम् अधिभूतम् इति प्रभुः यतैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तः शरीराकाशात् पुरुषस्य विचेष्टतः ओजस्सगो बलं जज्ञे ततः प्राणो महानसुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवम् इवानुगाः प्राणेन क्षिपताक्षुत् दृढन्तराजायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालु निर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया यो अधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वै तस्य सुचिरं निरोधः समजायत नासिके निरभिद्येतां दोदूयति नभस्वती तत्र वायुर्गन्धवहो घ्राणो नसि जिगृक्षतः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिगृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्य
लघुगुर्वोष्णशीततां जिगृक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणो वृतः हस्तोरुरुहतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आधानम् उभयाश्रयम् ततिं जिगीषतः पादौ रुरुहाते अभिकामिकाम् पद्म्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यत शिष्णो वै प्रजानन्दामृतार्तिनः उपस्थास्तिकामानां प्रियं तद्वुभयाश्रयम् उत्सिसृक्षोर्धातुमलं निरभिद्यत वैगुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आसिसृप्सोः पुरपुर्या नाभिद्वारम् अपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये निधिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च त्वक्चर्म मांसरुधिर मेधो मज्जास्ति धातवः भूम्यब्देजो मया सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी ये तद्भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवत् रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टि विपश्चितः स वाच्यवाचकतया भगवान् ब्रह्मरूपदृक् नामरूपक्रिया धत्ते स कर्मा कर्मकः परः प्रजापतिन् मनुन् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् विद्यात्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् कूष्माण्डोन्मादवेताळान् यातुधानान् गृहानपि उघान् मृगान् पशून् वृक्षान् गिरीन्द्रपसरीसृपान् द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला कुशला मिश्राः कर्मणां गतयस्विमाः सत्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्येकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदैकैकतरुण्याभ्यां स्वभाव उपहन्यते स ये वेदं जगद्धाता भगवान् धर्मरूपदृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टम् इदमात्मनः सन्नियच्छति कालेन गणानीकम् इवानिलः
इत्थं भावेन कथितो भगवान् भगवत्तमः नीतं भावेन हि परं द्रष्टुं नर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयं तु ब्रह्मणः कल्पः स विकल्प उदाहृतः विधि साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद्व्याख्यास्ये पाद्मं कल्पमतो शृणु। शौनक उवाच यदागनो भवान् सूत क्षत्ता भागवतोत्तमः चचार तीर्थानि भुवः त्यक्त्वा बन्धून् सुदुस्त्यजान् पुत्रकौशारवेशस्य संवादो अध्यात्मसंश्रितः यद्वा स भगवांस्तस्मै पृष्टस्तत्त्वम् उवाचः ब्रूहि नस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः। सूत उवाच राज्ञा परीक्षिता पृष्टो यद्धवोचन्महामुनिः तद्वो अभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे अष्टादशसाहस्र्यां संहितायां पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः। इति द्वितीयस्कन्धः समाप्तः। हरिः ओं तत्सत्।